रक्षिरक्षिगणार्तिच्च रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राता भवान्नवात्। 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 रक्षिरक्षिगणार्तिच्च रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता
त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राताभवान्वात् रक्षरक्षिगणाध्यक्ष रक्षिते लोके नायकः
भक्तनाभाम्यं कर्ता त्राता भवान्नवात्। रक्ष रक्ष गणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राता भवान्नवात्। रक्ष रक्ष गणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राता भवान्नवात्। रक्ष रक्ष गणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राता भवान्नवात्। रक्ष रक्ष गणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राता भवान्नवात्। रक्ष रक्ष गणाध्यक्ष रक्षिते लोके नायकः भक्तनाभाम्यं कर्ता त्राता भवान्नवात्।